क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखन् देहवद्भिरवाप्यते क्लेशो तालव्यशो दीर्घमतो क्लेशो धिकतरस्ते शां धि महाप्राणक्षमुत अनकूतु धिकतरस्ते शां रस्ते शाम मूर्धन्य धी। शा दीर्घमुतो क्लेशो धिकतरस्ते शां अव्यक्तासक्त आमेदाघात व्यामेदाघात सामेद आघाता अव्यक्तासक्त अव्यक्तासक्त चेतसां चेतसाम् अव्यक्तासक्त चेतसाम् अव्यक्ता हि अव्यक्ता हि हि ह्रस्वमु గతిర్ దుఃఖం గతిర్ గతికి ర కలిపి గతిర్ దుఃఖన్ దూ తర్వాత విసర్గ ఉచ్చారణ చేసి మహాప్రాణ అక్షము ఖ అనుస్వారము అన్ ఉచ్చారణ గతిర్ దుఃఖన్ అవ్యక్తాహి గతిర్ దుఃఖం देह वद्भिर वाप्यते देह वद्भिर वापकि महाप्राणाक्षं भद्भिर अनुकूडु वद्भिर वद्भिर वाप्यते वापकपाकि यावत् वाप्यते देहवद्भिरवाप्यते पूर्तिश्लोकं क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता, अव्यक्ता हि गतिर्दुःखन् देहवद्भिरवाप्यते